में जिस नाम वो श्री राम है। श्री राम ही आकाश है, श्री राम अवनी धाम है। अन्वीयमानो रक्षोभिः ययौ सुखमरिन्दमः हनुमांश्चारयामास राक्षसानां महापुरीम् अथा पश्यद्विमानानि विचित्राणि महाकविः सर्वलङ्का विनाशिनीम् करलङ्कालपाशेन सीता विग्रहरूपिणा स्वयं स्कन्धावसक्तेन क्षममात्मनि चिन्त्यताम् सीतायास्तेजसा दग्धा रामकोपप्रपीडिता दह्यमानामिमां पश्यतः रोक्षप्रभक्तिं शुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभाव्रजकाशिरेभ्यः महेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणो धियो वा रुद्रोऽग्निरन्तो धनदश्च सोमः नवानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्च तुलाधनस्य